नमस्कारः। ईपीजी पाठशालायां भवतां समेषां पुनरेकवारं स्वागतम्। अहमस्मि श्यामदेवमिश्रः। अहं राष्ट्रीयसंस्कृतसंस्थाने मुक्तस्वाध्यायपीठे ज्योतिषशास्त्रे वरिष्ठसहायकाचार्योऽस्मि। मित्राणि, सम्प्रति भवन्तः बृहज्जातकस्य राजयोगाध्यायम् इति आश्रित्य पाठं पठिष्यन्ति। मित्राणि, गते पाठे भवन्तः अष्टकवर्ग इति पाठं पठितवन्तः। भवद्भिः अधीतं यत् सूर्यादिग्रहम् अतिरिच्य लग्नस्य अपि तत्र वर्गः भवति, अतः अयम् अष्टकवर्गः इति नाम्ना प्रसिद्धः। अष्टकवर्गस्य उपयोगः गोचरवशात् फलज्ञानाय क्रियते। तत्र प्रत्येकं ग्रहस्य प्रस्ताराष्टकवर्गः निर्धारितः अस्ति, अर्थात् कः ग्रहः गोचरवशात् जन्मस्थ कुण्डल्याः स्थानात् कस्मिन् कस्मिन् स्थले शुभम् अथवा कस्मिन् कस्मिन् स्थले अशुभं भवति इति भवद्भिः सम्यक्तया गते पाठे अधीतं। सम्प्रति अस्मिन् पाठे राजयोगम् इति विषयमाश्रित्य ज्ञानं लप्स्यन्ति। तत्र आदौ प्रस्तावना। मित्राणि, विदितमेवास्ति तत्र भवतां यत् स्कन्धत्रयात्मके ज्योतिषशास्त्रे अयमेव होरास्कन्धः मुख्यतया ज्योतिषस्य प्राणभूतः, लोकोपकारी, मानवानां कृते सदा उपयोगी, सद्यश्चमत्कारी भवति। ग्रहाणां योगायोगेनैव पुरुषादिकस्य भाविफलविचारोऽत्रोपलभ्यते। तैस्तैर्योगायोगैः अयं स्त्रीपुरुषो वा कस्मिन् समये भाग्योदयम् उपयास्यति, जातकस्य शरीरसौख्यं पूर्णं वर्तते वा न वा, विकलांगः, अंधः, दीनः वा अयं, मूकत्व बधिरत्वं कीदृशं, पूर्णम् अपूर्णं वा इति, अयं राजा दरिद्रः वा, पंडितः मूर्खः वा, दुर्बलः सबलः वा इति विविधप्रकारेण जातकग्रन्थेषु सर्वत्र दृश्यते। एभिर्योगैरेव मातृपितृ पुत्र जाया भृत्यादिकानां सुखमपि निर्दिष्टं भवति। कदाच येषां सम्बन्धिनां मृत्युः योगः, अरिष्टयोगश्च एभिरेव योगैः प्रदर्शितः। कीदृशी च अस्य जीवकेति सापि ग्रहयोगमधिकृत्य अधिगन्तुं शक्यते। अतश्च विलक्षणोऽयं ग्रहयोगविज्ञानप्रकारः। अयं प्रकारः एव अस्य ज्योतिर्विज्ञानस्य मूलम्। अत्रैव सर्वैः होराशास्त्रविचक्षणैः अनुसन्धानं विहितमस्ति। अयं प्रकारः न केवलं भारतीयैरेव अङ्गीकृतः, अपि तु पाश्चात्यैरेव स्वीकृतः। यवनाचार्यैः यावनीभाषायां बालादियोगादीनां विविधप्रकारेण ताजिकशास्त्रे निरूपणं विहितम्। आङ्ग्लभाषाभिज्ञैः यूरोपदेशीयैरपि ज्योतिर्विद्भिः काम्बिनेशन् इति शब्देन विविधयोगानुरूपफलनिर्देशनं पल्लवितं च। तर्हि एवं प्रकारेण योगस्य महत्त्वं फलितज्योतिषे अत्यधिकं वर्तते। तत्र योगाः अपि द्विविधाः मुख्यतया, अशुभयोगाः, शुभयोगाः। नाम ये योगाः शुभप्रदाः, शुभफलं यच्छन्ति ते शुभयोगाः, अथ च केचन अशुभयोगाः अपि भवन्ति। गतपाठेपि नाभसयोगाध्याये बहवः योगाः तादृशाः आसन् ये अशुभप्रदाः आसन्, एवं बहवः एतादृशाः अपि आसन् ये शुभप्रदाः आसन्। सम्प्रति शुभप्रदयोगेषु यः अन्यतमः भवति राजयोग इत्याख्यः, तस्य विषये ज्ञानं भवन्तः करिष्यन्ति। राजयोग इति कथनेन येन योगेन जातकः राजकीयं लाभं प्राप्नोति अथवा राजादिवत् सुखमाप्नोति, सः योगः राजयोगः इति कथ्यते। तस्य राजयोगस्य विशदतया वर्णनम् अस्मिन् अध्याये वर्तते। तर्हि आगच्छन्तु अमुं पाठं पठामः। ग्रहयोगानां बलाबलत्वम्। अत्र राजयोगवर्णने निम्नाङ्कितानां प्रकाराणां ज्ञानम् आवश्यकम्। तेनैव योगानां बलाबलत्वं विज्ञायते।
प्रथमं तावत् अनेकग्रहयोगेन एव ग्रहयोगः भवति, न तु एकेन ग्रहेण। यदा ग्रहयोगः, यदा कोऽपि योगः सङ्घटते तर्हि तदर्थं तु न्यूनातिन्यूनं द्वयोः ग्रहयोः स्थितिः आवश्यकं। केवलम् एकेनैव ग्रहेण न कोऽपि योगः भवितुम् अर्हति। अपरं वर्तते ग्रहाणां शुभाशुभत्वमपि प्रकारद्वयेन ज्ञायते। प्रथमं तावत् स्वाभाविकं शुभाशुभत्वम्, अपरं भावराशिग्रहयोगानुरूपं प्राकृतिकं शुभाशुभत्वं वा। अथ च तृतीयं बिन्दुः भवति समत्वम्, अर्थात् न शुभत्वं न अशुभत्वम्। अत्र तृतीयः भेदः अपि स्वतः एव अङ्गीक्रियते। तर्हि एकैकस्य लक्षणम्। आदौ प्रथमस्य लक्षणं गुरुशुक्रौ शुभग्रहसंयुतः बुधः एवं क्षीणरहितः चन्द्रः, एते स्वाभाविकरूपेण शुभग्रहाः भवन्ति। द्वितीयस्य लक्षणं त्रिकोणनेतारः, अर्थात् जन्मकुण्डल्यां लग्न पंचम नवम भावानाम् अधिपाः ग्रहाः, अथ च केन्द्रपतयः नाम लग्न चतुर्थ सप्तम दशम भावानाम् अधिपाः, एते स्वाभाविकरूपेण शुभाः भवन्ति। तथा त्रिषडायेशाः ये भवन्ति, अर्थात् तृतीय षष्ठ एकादश भावानाम् अधिपाः, ते अशुभाः भवन्ति। तृतीयस्वरूपं द्वितीय द्वादश भावाधिपौ समौ, अर्थात् योगानुरूपं शुभाशुभत्वं प्रयच्छतः। महर्षि पराशरानुसारेण अष्टम भावाधिपतिः अपि मध्यमः, परं जातकग्रन्थेषु अशुभ एव असौ अङ्गीकृतः। राशिभावनिरूपणं पुरस्सरम् एतेषां ग्रहाणां पृथक् पृथक् लग्नानुसारेण शुभाशुभत्वं फलादेशार्थं निरूपितमस्ति। तत्र सम्प्रति 12 लग्नेषु ग्रहाणां शुभाशुभत्वम् उच्यते। तत्र प्रायः अत्र शुभाशुभत्वं यदुक्तं वर्तते तत्र लघुपाराशरी ग्रन्थम् आश्रित्य अपि विचारः कृतः विद्यते। आदौ मेषलग्नम्, अस्मिन् लग्ने भौमः अष्टमेशोऽपि न अशुभप्रदः लग्नेशत्वात्। यतोहि उक्तं वर्तते भाग्यव्ययाधिपत्येन रन्ध्रेशो न शुभप्रदः स एव शुभसन्धाता लग्नाधीशोऽपि चेत् स्वयं। यदि सः लग्नाधीशः अपि भवति तर्हि शुभप्रदः भवति। अत्र मेषलग्ने भौमः अष्टमेशस्तु वर्तते, किन्तु लग्नेशः अपि वर्तते, अतः असौ अशुभप्रदः न भवति। पुनः अत्र विशेषः गुरुशनियोगे, यतोहि गुरुः त्रिकोणाधिपतिः, शनिः केन्द्राधिपतिः, परं शनेः एकादशेशत्वान् न शुभत्वम् इति आशयः। इत्थं तयोः पञ्चमेश नवमेशत्वात् योगः उत्पद्यते। तदतिरिच्य शनि बुध शुक्राः एते पापाः ज्ञेयाः। अत्र शुक्रः तु मारकेशः भवति, शनि बुधौ त्रिषडायाधीशौ, अतः एतेषां परस्परं सम्बन्धः अशुभप्रदः भवति, अशुभयोगं जनयति। शुक्रस्य द्वितीय सप्तमाधिपत्वान् मारकत्वं स्वतः एव सिद्धं। सम्प्रति विषलग्नं गुरुशुक्रचन्द्राः त्रिषडायेशाः पापाः शनिसूर्यौ शुभौ भवतः, बुधः अल्पशुभप्रदः, गुरुशुक्रचन्द्रभौमाः मारकाः सन्ति। शनेः अत्र नवमेश दशमेशत्वात् राजयोगकारकत्वं सिद्ध्यति। मिथुनलग्नं मिथुनलग्ने भौमसूर्यौ त्रिषडायेशौ, शुक्रः शुभः, शनिः भाग्येशोऽपि सन् गुरुणा सह न पूर्णयोगफलप्रदः। शनेः अष्टमेशत्वं गुरोः केन्द्राधिपत्यत्वं च भवति, अतः उभयोः तावत् शुभता न भवति। चन्द्रः मारकेशः, किन्तु अस्य चन्द्रस्य तथा अशुभता न स्यात्, यतोहि रविचन्द्रौ तु केवलम् एकैकस्यैव भावस्य अधिपौ भवतः। पुनः कर्कलग्नं कर्कलग्ने गुरुचन्द्रभौमाः एते शुभग्रहाः, यतोहि एते केन्द्रत्रिकोणेशाः भवन्ति। भौमश्च अत्र मुख्ययोगकारकः भवति। पुनः शनिश्च मुख्यमारकः, सूर्यश्च साहचर्यात् शुभाशुभफलं ददाति। सिंहलग्ने बुध शुक्र शनयः पापाः, यतोहि एते त्रिषडायपतयः। भौमगुरुसूर्याः शुभाः, यतोहि एते त्रिकोणेशाः, लग्न पंचम नवमेशाः। शनिश्च मारकः एवं चन्द्रः साहचर्यात् शुभाशुभफलं ददाति। अस्मिन् लग्ने अपि भौमः विशेषराजयोगदायकः भवति। कन्यालग्ने भौमचन्द्रौ पापौ, यतोहि त्रिषडायेशौ, गुरुः केन्द्राधिपतिदोषयुक्तः, अतः समः,
बुध शुक्रौ शुभौ योगकारकौ यतो हि केन्द्रत्रिकोणयोः अधिपौ एवं सूर्यश्च साहचर्यात् फलप्रदः भवति। तुलालग्नं पश्यतु। तुलालग्ने शनिबुधौ शुभौ भवतः। अत्र शनिस्तु विशेषयोगकारकः भवति। यथा पूर्वमस्माभिः उदीरितं यत् अयं शनिः तुलालग्ने चतुर्थपञ्चमभावयोः अधिपः भवति। पुनश्च चन्द्रबुधावपि राजयोगप्रदौ भवतः यतो हि नवमेष दशमेषौ तौ। पुनः गुरुरविभौमाः पापाः यतो हि एते त्रिषडायेषः भवन्ति। गुरुभौमौ मारकौ स्तः। शुक्रः शुभफलप्रदः भवति लग्नेशाष्टमेषत्वात्। सम्प्रति वृश्चिकलग्ने कः ग्रहः शुभः कः अशुभः इति पश्यतु। शनिशुक्रबुधाः पापाः भवन्ति। किमर्थं? यतो हि त्रिषडायेषाः। गुरुचन्द्रौ शुभौ यतो हि त्रिकोणेशौ, अथ च रविचन्द्रौ नवमदशमेशौ, अतः राजयोगप्रदायकौ। पुनः भौमः समः एवं शुक्रः पापः मारकश्च भवति। धनुलग्ने शुक्रः पापः। किमर्थं? यतो हि सः षष्ठ एकादश भावयोः अधिपः। पुनः रविगुरुभौमाः शुभाः यतो हि ते त्रिकोणेशाः। रविबुधौ विशेषराजयोगकारकौ यतो हि नवम दशम भावयोः अधिपौ भवतः। पुनश्च शनिः मारकः। चन्द्रस्तु अष्टमेशत्वात् समफलप्रदः। मकरलग्नं। मकरलग्ने भौमगुरुचन्द्राः पापाः भवन्ति। तथा बुधशुक्रौ शुभौ राजयोगकारकौ भवतः। एवं शनिः लग्नेशत्वात् न स्वयं मारकः। अत्र भौमाद्याः पापग्रहाः मारकाः सन्ति। किञ्च सूर्यः असौ अष्टमेशः, अतः अष्टमेशत्वात् साहचर्यात् सह शुभाशुभफलं ददाति। इत्थं सूर्यः समः इति वक्तुं शक्यते। अत्र अस्मिन् मकरलग्ने शुक्रः विशेषराजयोगप्रदः। पुनः कुम्भलग्नं। कुम्भलग्ने गुरुचन्द्रभौमाः पापाः भवन्ति। किमर्थं? यतो हि एते त्रिषडायेषाः। शनिशुक्रौ शुभौ भवतः। अत्रापि शुक्रः विशेषयोगकारकः भवति यतो हि अयं शुक्रः चतुर्थनवमभावयोः अधिपः भवति। गुरुरविभौमाः मारकाः, बुधश्च समः। अन्तिमं मीनलग्नं पश्यतु। रविशनिशुक्राः पापाः यतो हि त्रिषडायेषाः। भौमचन्द्रौ शुभौ एवं गुरुभौमौ राजयोगकारकौ, शनिबुधौ मारकौ भवतः। सम्प्रति यः अस्माभिः राजयोगः इति उच्यते खलु, तस्य राजयोगस्य उत्पत्तौ सम्बन्धचतुष्टयं विशिष्य द्रष्टव्यं। यतो हि एतैः सम्बन्धैरेव राजयोगः उत्पद्यते। तत्र अन्योन्यराशिसम्बन्धः, परस्परदृष्टिसम्बन्धः, अन्यतरदृष्टिसम्बन्धः, अथ च युतिसम्बन्धः इति एते चत्वारः सम्बन्धाः भवन्ति यैः राजयोगः सम्पद्यते अथवा यः कोऽपि योगः सम्पद्यते। तर्हि एकैकं पश्यामः सम्प्रति। अन्योन्यराशिसम्बन्धः। तत्र प्रथमसम्बन्धे भावैकस्य स्वामिनः अन्यभावे स्थितः तथा अन्यभावस्य स्वामिनः पूर्वस्मिन् भावे अवस्थानं। यथा नवमाधिपतिः दशमे, दशमाधिपतिः नवमे। यथा अत्र कुण्डल्यां पश्यतु। धनुलग्नस्य कुण्डल्यां सूर्यः नवमेशः सन् दशमे एवं बुधः दशमेशः सन् नवमे वर्तते। पुनः परस्परदृष्टिसम्बन्धः। यदा ग्रहौ अन्योन्यं पश्यतः, यथा मेषस्थः सूर्यः सप्तमस्थं भौमं पश्येत्, तथैव भौमः अपि लग्नस्थं सूर्यं पश्येत्। तदतिरिच्य अन्यतरदृष्टिसम्बन्धः। एकस्य ग्रहस्य अन्यग्रहस्योपरि दृष्टिः स्यात्, पूर्वस्य तु अन्यतरदृष्टिसम्बन्धः भवेत् इति अयं तृतीयः सम्बन्धः। यथा लग्नस्थः शनिः तृतीयस्थं सूर्यं पूर्णदृष्ट्या पश्यति, परं सूर्यस्य दृष्ट्यभावः वर्तते। अथ च युतिसम्बन्धः, यदा सहावस्थानसम्बन्धः इति वक्तुं शक्यते। यथा वृश्चिकलग्ने अत्र भौमगुरौ लग्नस्थौ रविचन्द्रौ दशमस्थौ इति। अत्र पक्षद्वयं शुभाशुभमपि सुविचारणीयम्। शुभपक्षः तत्र यदि योगकारकः शुभग्रहः स्यात्, योगकारकस्य शुभग्रहेण सह अवस्थानं भवेत्, योगकारकोपरि शुभग्रहस्य दृष्टिः पतेत्, योगकारकग्रहस्य उच्चत्वं, मित्रग्रहे अवस्थानम्। अशुभपक्षाः के? योगकारकः अशुभग्रहः, योगकारकस्य अशुभग्रहेण सह युतिः, योगकारकस्य नीचत्वम् अथवा शत्रुगृहे अवस्थानम्। अत्र ग्रहाणां
षड्बलादिविचारः विद्यते तैः राजयोगानां फलादेशः सम्भवति। बृहज्जातके राजयोगविषये यवनाचार्याणां मतम् एवं वर्तते। तत्र जीवशर्मणः मतं सर्वप्रथम राजयोगरूपेण वराहमिहिरेण प्रत्यपादि। प्राहुर्यवनास्वतुङ्गैः क्रूरैः क्रूरमतिर्महीपतिः क्रूरैस्तु न जीवशर्मणः पक्षे क्षित्यधिपः प्रजायते। अर्थात यस्य जातकस्य जन्मसमये पापग्रहैः स्वोच्चस्थैः जातः महीपतिः भवति, किन्तु पापबुद्धिः इति कथयन्ति। असौम्यैः उच्चगतैः मिश्रस्वभावः राजा भवति। एष एव मणित्थेन अभिहितः। तत्र उच्यते पापैः पापमतिः स्वोच्चगतैः धर्मवांस्तथा सौम्यैः व्यामिश्रैर्मिश्रमतिः पृथ्वीशो जायते मनुजः इति। जीवशर्मणः पक्षे क्रूरैस्तु उच्चगतैः न राजा प्रजायते, किन्तु राज्ञा समं धनवान् भवति। तथा च तद्वाक्यं पापैः उच्चगतैः जाता न भवन्ति नृपानराः किन्तु वित्तान्वितास्ते स्युः क्रोधिनः कलहप्रियाः इति। अत्र वराहमिहिरस्य यवनेश्वरमतम् अभिप्रेतम्। त्रिप्रभृतिभिः उच्चस्थैः नृपवंशभवाः भवन्ति इति सर्वजातकेषु प्रसिद्धम्। तत्र एतावद् यवनानां मतभेदः। पञ्चादिभिः अन्यकुलोद्भवश्चापि राजानः भवन्ति, विशेषतः यदि ते त्रिकोणगताः स्युः। सम्प्रति 32 राजयोगानां लक्षणानि। वक्रार्कजार्कगुरुभिः सकलैस्त्रिभिश्च स्वोच्चेषु 16 नृपाः कथितैकलग्ने द्व्येकाश्रितेषु च तथैकतमे विलग्ने स्वक्षेत्रगे शशिनि 16 भूमिपाः स्युः। वक्रार्कजार्कगुरुभिः भौम शनि सूर्य जीवैः सकलैः सर्वैश्चतुर्भिः इति स्वोच्चेषु स्थितैः कथितैकलग्ने अर्थात येषां चतुर्णां कथितग्रहाणां मध्यात् एकैकस्मिन् लग्नगते 4 राजयोगाः भवन्ति। तथा त्रिभिश्च येषामेव मध्यात् त्रिभिः स्वोच्चगतैः तेषु मध्यात् एकैकस्मिन् लग्नगे कथितैकलग्ने 12 राजयोगाः उत्पद्यन्ते। एवम् आहत्य 16 जाताः। एतेषां मध्यात् द्वाभ्याम् उच्चगताभ्याम् अनयोः मध्यात् एकस्मिन् लग्नगते चन्द्रे कर्कस्थे तेषामेव भौम शनि सूर्य गुरूणां मध्यात् ग्रहद्वये स्वोच्चाश्रिते तदेकतमे विलग्ने 12 राजयोगाः भवन्ति। एकाश्रितेषु तु तेषामेव मध्यात् एकस्मिन्नुच्चाश्रिते तस्मिन्नेव विलग्ने स्वक्षेत्रगते चन्द्रमसि। तद्यथा मेषे अर्कः कर्कटे जीवः तुले सौरः मकरे कुजः शेषः यथेष्टम्। ईदृश्यां ग्रहसंस्थायां मेषलग्ने एकः योगः, कर्कटे द्वितीयः, तुलायां तृतीयः एवं मकरे चतुर्थः इति 4 राजयोगाः भवन्ति। तत्र तदर्थं कुण्डल्यः पश्यन्तु। तत्र मेषलग्ने एकः योगः, कर्कटे द्वितीयः, तुलायां तृतीयः एवं मकरे चतुर्थः योगः भवति। एवमेव त्रिभिः अत्र पश्यन्तु। सूर्यः उच्चङ्गतः, गुरुश्च उच्चङ्गतः, शनिः अपि उच्चङ्गतः, अथ च मङ्गलः अपि उच्चङ्गतः कर्कलग्नस्य कुण्डली मेषलग्नस्य कुण्डल्यां। तथैव कर्कलग्नस्य कुण्डल्यां पुनः एते एव ग्रहाः अर्थात गुरुः लग्ने, शनिः चतुर्थे, मङ्गलः सप्तमे एवं सूर्यः दशमे उच्चङ्गताः यदि स्युः तर्हि कर्कलग्ने द्वितीयः, तथैव तुलालग्ने तृतीयः भविष्यति। तत्र तुलालग्ने शनिः लग्ने भविष्यति, मङ्गलः चतुर्थे, सूर्यः सप्तमे एवं गुरुः दशमे। एवमेव मकरलग्ने यत्र लग्नगतः मङ्गलः, चतुर्थस्थः सूर्यः, सप्तमस्थः गुरुः एवं दशमस्थः शनिः उच्चङ्गतः स्यात्। इत्थम् एव एते 4 राजयोगाः उत्पद्यन्ते। पुनः त्रिभिः स्वोच्चगतैः विभिन्नलग्नगैः 12 राजयोगाः भवन्ति। यथा उदाहरणार्थं मेषलग्ने एकः योगः यत्र सूर्यः लग्ने, गुरुः चतुर्थे एवं शनिः सप्तमे। तथैव पुनः कर्कलग्ने एवञ्च तुलालग्ने कुण्डलीषु स्थितिः प्रदर्शिता वर्तते राजयोगस्य।
पूर्वोक्तैः सह इत्थं सप्तराजयोगाः सम्भवन्ति। अथ मेषे अर्कः, कर्के जीवः, मकरे भौमः, शेषाः यथेष्टम्। अत्रापि त्रयः राजयोगाः सन्ति। अत्र शनैश्चरः नास्ति। पुनः मेषे अर्कः, तुले सौरः, मकरे भौमः, अत्र जीवः न स्यात्। तर्हि पुनः त्रयः राजयोगाः उत्पद्यन्ते। यथा कुण्डल्यां मेषलग्ने एकः योगः, यत्र लग्ने सूर्यः, सप्तमे शनिः एवं मङ्गलः दशमे। अत्र गुरुः उच्चङ्गतः नास्ति। तथैव तुलायामपि गुरुं हित्वा अन्ये एते त्रयः यदा उच्चङ्गताः स्युः तत्र तुलालग्ने शनिः भविष्यति। तथैव मकरलग्ने अपि गुरुः उच्चङ्गतः नास्ति। अन्ये त्रयः मङ्गलः, सूर्यः, शनिः एते उच्चङ्गताः सन्ति। तर्हि एतादृशः योगः सम्भवति। पुनः कर्कटे जीवः, तुले शनैश्चरः, मकरे भौमः। अत्र सूर्यस्य उच्चङ्गतत्वेन स्थितिः न वर्तते। इत्थं पुनः त्रयः राजयोगाः सम्भवन्ति, कर्कलग्ने, तुलालग्ने अथ च मकरलग्ने। इत्थं षोडशराजयोगाः चतुर्भिः त्रिभिः स्वोच्चगतैः तदेकतमे लग्ने गते सति उत्पद्यन्ते। द्व्येकाश्रितेषु योगेषु यावत् कर्कटे चन्द्रमा न भवति तावद् योगाः एव न भवन्ति। द्व्याश्रितेषु योगेषु कर्कस्थे चन्द्रे 12 राजयोगाः कथ्यन्ते। यथा मेषे अर्कः, कर्कटे जीवचन्द्रौ, ईदृश्यां संस्थायां मेषलग्ने एकः योगः, कर्कटे द्वितीयः। अथ मेषे अर्कः, कर्कटे चन्द्रः, तुलायां सौरः, तदा मेषे तृतीयः, तुलायां चतुर्थः। अथ मेषे अर्कः, कर्कटे चन्द्रः, मकरे भौमः, शेषः ग्रहः यथेष्टम्। तदा मेषे पंचमः, मकरे षष्ठः। अथ कर्कटे जीवचन्द्रौ, तुलायां शनिः, शेषः यत्र कुत्रापि, तदा कर्कलग्ने सप्तमः एवं तुलालग्ने अष्टमः राजयोगः भवति। एवमेव कर्कटस्थौ चन्द्रजीवौ, मकरे भौमः, शेषः यथेष्टम्। तदा कर्कटे नवमः एवं मकरे दशमः राजयोगः। तथैव तुलायाम् अर्कजः, मकरे भौमः, कर्कटे चन्द्रः, तदा तुलायाम् एकादशः एवं मकरे च 12 इति द्व्याश्रितराजयोगाः सम्भवन्ति। अर्थात् प्रत्येकस्मिन् लग्ने द्वौ ग्रहौ उच्चस्थौ चन्द्रश्च स्वराशिस्थः स्यात्। तदा एव उपर्युक्ताः 12 राजयोगाः सम्भवन्ति। एकाश्रितेषु उच्चस्थेषु 4 राजयोगाः भवन्ति। ते क्रमशः मेषलग्ने उच्चस्थः सूर्यः, कर्कटस्थे चन्द्रः एकः, कर्कलग्ने स्थितौ चन्द्रजीवौ तदा द्वितीयः, कर्कस्थे चन्द्रे तुलायां सौरः, तस्मिन्नेव लग्ने तुलायां तृतीयः, एवं कर्कस्थे चन्द्रः, मकरस्थे भौमः, तस्मिन्नेव मकरलग्ने चतुर्थः। एवं पूर्वैः 12 सह आहत्य 16 राजयोगाः उक्ताः। पुनः पूर्वोक्तश्लोके 16 योगाः, अत्र 16 योगाः आहत्य 32 राजयोगाः मया उक्ताः। अथ बृहज्जातके आचार्यैः 44 राजयोगाः अपि उक्ताः। वर्गोत्तमगते लग्ने चन्द्रे वा चन्द्रवर्जिते चतुराद्यैर्ग्रहैर्दृष्टे नृपाः 22 स्मृताः। जन्मकाले यस्य जातकस्य जन्मकुण्डल्यां जन्मलग्नं वर्गोत्तमगतं स्यात्, अर्थात् तस्मिन्नेव राशौ नवांशकुण्डल्यामपि लग्नं भवेत्, तदा वर्गोत्तमलग्नं भवति। तत्र मेषलग्ने यदि प्रथमः नवांशः नवांशकुण्डल्यामपि स्यात् तर्हि मेषे प्रथमः नवांशः मेषस्यैव भवति। अतः नवांशकुण्डल्यामपि लग्नं मेषलग्नमेव। अनेनैव प्रकारेण जन्मकालिकश्चन्द्रोऽपि यदि वर्गोत्तमः स्यात् तर्हि 22 लग्नात् 22 चन्द्राच्च 44 राजयोगाः सम्भवन्ति। उभयोः लग्नचन्द्रयोः चन्द्रवर्जितैः अन्यग्रहैः चतुराद्यैः दृष्टिः चतुर्भिः पंचभिः षड्भिर्वा अवलोकिते तदा एव पूर्वोक्त 44 राजयोगाः सम्भवन्ति। अत्र लग्ने चन्द्रे वा चतुर्भिः दृश्यमाने 15 विकल्पाः, पंचभिः दृश्यमाने 6, षड्भिः दृश्यमाने एकः योगः सम्भवति। अतः आहत्य 22 लग्नात् एवं 22 चन्द्रात् आहत्य 44 राजयोगाः सम्भवन्ति। अन्येषां राजयोगानां लक्षणानि। कर्किणि लग्ने तत्स्थे जीवे चन्द्रसितज्ञैः आयप्राप्तैः मेषगतेर्के जातं विद्यात् विक्रमयुक्तं पृथ्वीनाथम् इति। यस्य जातकस्य जन्मनि कर्कलग्ने तत्रैव स्थिते गुरौ चन्द्रसितज्ञैः एकादशस्थैः
मेषस्थे दशमे आदित्ये जाते सति भूमिपतिः प्रतापसहितः जातकः भवेत्। अत्र अस्मिन् चक्रे उच्चस्थगुरुः लग्नस्थे कर्कराशौ लाभस्थानस्थितैः त्रिभिः शुभैः चन्द्रशुक्रबुधैः दशमस्थानस्थितोच्चः सूर्यः भवति। अतः अस्मिन् योगे उत्पन्नः जातकः भूपतिः विक्रमयुक्तः च भवति। पुनः एकं योगं पश्यन्तु। स्वोच्च संस्थे बुधे लग्ने भृगौ मेषूरणाश्रिते संजीवेस्ते निशानाथे राजा मंदारयोः सुते। बुधः स्वोच्च संस्थे कन्यागते लग्ने स्यात्, शुक्रः दशमस्थानस्थिते निशानाथे, चंद्र बृहस्पति संयुक्ते सप्तमस्थानगते मंदारयोः शनिभौमयोः पंचमस्थे जातः राजा भवति। उदाहरणं कन्यालग्नं, तत्रैव बुधः, मकरस्थौ शनिभौमौ, सप्तमस्थौ गुरुचन्द्रौ, दशमस्थाने मिथुनस्थे शुक्रः, तर्हि जातकः राजा भवति अनेन योगेन। अपरमेकं योगं पश्यन्तु। स्वर्क्षे शुक्रे पातालस्थे धर्मस्थानं प्राप्ते चन्द्रे दुश्चिक्याङ्गप्राप्तिप्राप्तैः शेषैर्जातः स्वामी भूमेः। आत्मीयराशौ स्थिते वृषतुलयोः अन्यतमे स्थे शुक्रे लग्नात् चतुर्थे चन्द्रे च नवमस्थे भाग्यस्थाने अन्यस्थाने अन्यग्रहैः रवि भौम बुध गुरु सौरैः तृतीय लग्नैकादशस्थानस्थैः जातः पृथिव्याः अधिपतिः भवति। तत्र एतत् जातं कुम्भलग्ने वृषे चतुर्थे शुक्रः, तुलायां नवमस्थे चन्द्रः, शेषाः ग्रहाः संभवं मेष कुंभ धन्विस्थाः। अस्यां जन्मकुंडल्यां चतुर्थे वृषराशिस्थः शुक्रः, नवमे चन्द्रः, शेषैः तृतीय लग्न एकादश स्थानस्थितैः एवं विधे योगे जातः राजपुत्रः राजा भवति, अन्यकुलजः धनवान् भवति। अथवा कर्कलग्ने चतुर्थे तुलायां शुक्रः, मीने चन्द्रः, शेषाः ग्रहाः तृतीय लग्न एकादशस्थाः यदा स्युः तदा अपि जातकः राजा भवति। अपरं योगं पश्यन्तु। सौम्ये वीर्ययुते तनुयुक्ते वीर्याढ्ये च शुभे शुभयाते धर्मार्थो पंचमेष्वशेषैर्धर्मात्मा नृपजः पृथिवीशः। अर्थात बुधः यदा बलयुक्तः लग्नस्थः भवेत्, शुभग्रहाः गुरुसुतयोः अन्यतमे यथासंभवं वीर्याढ्यश्च सबले धर्मस्थानगते अर्थात नवमगते इत्यर्थः। अवशिष्टग्रहैः यथासंभवं नवम द्वितीय त्रिषडाय दशमस्थानस्थितैः एवं विधे योगे जातः नृपपुत्रो धर्मात्मा राजा भवति, अन्यः कुलजः धनवान् भवति। तर्हि प्रियांशछात्राः एतावता अस्मिन् पाठे भवन्तः योगम् आश्रित्य विशिष्य राजयोगम् आश्रित्य ज्ञानं प्राप्तवन्तः। तत्र योगविषये इदं ज्ञातव्यं यत् प्रतिलग्नं केचन तु योगकारकाः ग्रहाः भवन्ति, यथा कर्कलग्ने मङ्गलः चतुर्थ दशमभावयोः अधिपतिः भूत्वा, इत्थं केन्द्रत्रिकोणभावयोः अधिपतिः भूत्वा कश्चन ग्रहः योगकारकः भवति। किन्तु योगाय केवलम् एकेन ग्रहेण योगः न सम्भवति, प्रत्युत द्वयोः ग्रहयोः द्व्यधिकानां ग्रहाणां यदा सम्बन्धः भवति तदा योगः उत्पद्यते। तत्र सम्बन्धः अपि चतुर्विधः उक्तः। तर्हि तान् सम्बन्धान् आश्रित्य यदा ग्रहाणां मध्ये योगः उत्पद्यते तदा कुण्डल्याम् एतादृशः योगः जातकाय शुभप्रदः विशिष्य राजयोगप्रदश्च भवति। राजयोगेष्वपि बहुविधाः राजयोगाः, तत्र यदा चत्वारः ग्रहाः उच्चङ्गताः स्युः तदतिरिच्य त्रयाणां ग्रहाणाम् उच्चङ्गते एवमेव द्वयोः ग्रहयोः उच्चङ्गते स्थिते, तथा च तेषां ग्रहाणां यदा परस्परं सम्बन्धः भवति तर्हि राजयोगाः उत्पद्यन्ते। तदतिरिच्य अस्मिन् पाठे भवन्तः 44 राजयोगानां विषये, 32 राजयोगानां विषये अथ च विशिष्टराजयोगानां विषये ज्ञानं प्राप्तवन्तः। मन्ये अस्य पाठस्य अध्ययनेन योगसम्बन्धि जिज्ञासानां भवतां शमनमपि जातं स्यात्।
अथ च राजयोगसम्बन्धि विविधाः विषयाः उद्भाविताः स्युः इति शं धन्यवादाः।